जी जी। प्रणम्यन्ते स्वामी चरण नहीं स्वामी चरण न सम्यक आगति धन। अच्छा। स्मयः स्वल्पमवशिष्टम्। ठीक है। अस्मिन् अस्य अधिकरणे अपशूद्रादिधिकरणे प्रायशः सर्वेषां मते अपशूद्राधिकरणे एक एव ऐकमत्यं वर्तते। शुगस्य तदनादरश्रवणात् तद्दिग् द्रवणात् सूच्यते हि क्षत्रियत्वावगतेश्च उत्तरत्र चैत्ररथेन लिङ्गात् संस्कारपरामर्शात् तदभावाभिलापात् च तद अनिर्धारणे च प्रवृत्तिः श्रवणाध्ययन प्रतिषेधात् स्मृतिश्च एभ्यः ये कति सन्ति एक द्वि त्रि चतुः पंचभिः सूत्रेभ्यः पंचसूत्रेभ्यः शूद्राधिकरण अपशूद्राधिकरणं तत्र साधितम्। इदानीं कंपनाधिकरणम्। य एतद्विदुरमृतास्ते भवन्ति एवं प्रासंगिकम् अविकारिनिरूपणं कृत्वा प्रकृतम् अनुसरति। कंपनाधिकरणं कंपनात् अंगुष्ठप्रमित पुरुष प्रकरणे कठवल्लीषु श्रूयते यदिदं किंच जगत् सर्वं प्राण येजति निःसृतं महदभयं वज्रमुद्यतं य एतद्विदुरमृतास्ते भवन्ति। तत्र कंपन हेतुः परमेश्वरो अन्यो वा सर्वं प्राण येजति निःसृतं यदिदं किंच जगत् सर्वं प्राण येजति निःसृतं इस निःसृतं प्राण येजति कंपयति अर्थात तत्र गति गत्यादि व्यपीक्षया एजिरी कंपने इत्यस्य इत्यनेन सर्वं प्राण एजयति एजति निःसृतं महद्भयं वज्रमुद्यतं य एतद्विदुः। तो निःसृतं महदभयं वज्रमुद्यतं य एतद्विदु य एतत् प्राणम् उद्यतं वज्रं महद्भयं जानन्ति ते अमृता भवन्ति। अर्थात प्राणाः तस्य प्राणाः न उत्क्रामन्ति इहैव तस्य प्रविलीयन्ते प्राणाः न तस्य प्राणाः उत्क्रामन्ते। तत्र कंपन हेतुः परमेश्वरो अन्यो वा इति संशयः। अंगुष्ठप्रमितं पुरुष प्रकरणम् अस्माभिरधीतम् अंगुष्ठमात्रं पुरुष अंगुष्ठं च समाश्रितः ईशानः भूतभव्यस्य विश्वं प्रीणाति विश्वभुक्। तत्र अंगुष्ठमात्र पुरुषः हृदयाकाशान्तरवर्ती पुरुषः तस्य कंपन हेतु तस्मात् प्राणः विनिश्रितं प्राणः निःसृतं प्राणः येजति तो सब प्राणः स्वतः निर्गच्छति यद्वा परमेश्वरः तस्य प्रेरकः परमेश्वरात् लब्धसत्ताकः प्राणादयः स्वस्वव्यापारे प्रवर्तन्ते इति वा स्थितिः। तद्भवति संशयः। अत्र प्राणशब्द निर्दिष्ट जनित भयेन सकल कंपनम उच्यते। प्राणेन परमेश्वरस्य जगलजलभय प्रदान मधुर स्वभावत्वात् स्वभावस्य परम कारणस्य जगत्कंपन हेतुत्वं युक्तं। परमेश्वरः सर्वान् न भीषयति परम कारुणिकत्वात् परमेश्वरस्य प्राणादि विधौ सर्वेषां कंपनादि उत्पादनं भयादि हेतुत्वं न युक्तियुक्तम्। अतएव पूर्वपक्षः तत् परमेश्वरः न भवति परमेश्वरन्यः कश्चित् भवति इति पूर्वः पक्षः। शोभनम् भट्टी भविवर्य जी स्वामी चरण। तस्मात् वज्रश्रुतेर अशनिः कंपन हेतुः अस्य मंत्रस्य आधे यत्तोक्तं महद्भयं वज्रमुद्यतं य एतद्विदरमृतास्ते भवन्ति। महद्भयं वज्रमुद्यतम् अर्थात उद्यतं वज्रम यथा उद्यतं वज्रम वीक्ष्य जना धियाः
कम्पायमानाः पलायन्ते एवमेव एतद् य एतद्विदुः ये यावन्न जानन्ति तावत् ते भीताः त्रस्ताः तिष्ठन्ति य एतं जानन्ति एतत् एनं जानन्ति प्राणं वा ते मृताः अमृताः भवन्ति। तो तस्माद् वज्रश्रुतेरशनिः कम्पनहेतुः परमेश्वरस्य परमकारुणिकत्वात् जनानां भीषणादिकं परमेश्वरोचितं नास्ति। अतएव वज्र उद्यतं वज्र एव वज्र नाम अशनिः कम्पनहेतुः। तृतीयः पक्षः यद्वा प्राणवायुः कम्पनहेतुः प्राणश्रुतेः प्राणस्य तत्र वायुव्यात्मकत्वात् प्राणस्य वायोः प्राणात्मकत्वात् चलनहेतुत्वेन प्राणे निमित्ते सर्वमिदं जगत् शरीरं चलति। यदिदं किञ्च तत्सर्वं प्राण एजति तत्र एजरि इति प्राणस्य वायुव्यात्मकत्वात् एव वायोः ये केचन गुणाः सन्ति। वायोः कति सन्ति गुणाः? चलन वलन धावना कुंजन प्रसारण उत्क्षेप किं चलन वलन धावन आकुंचन प्रसारण उत्क्षेप उत्क्षेपन उत्क्षेप अपक्षेप उत्क्षेपनादय वायोः सर्वेऽपि गुणाः तत्र गत्यात्मकत्वं भवति वायोः तेन निमित्ते सर्वमिदं जगत् शरीररूपं चलति। यदिदं किञ्च जगत् सर्वं प्राण येजति निःसृतम् इत्यत्र तत्र उपपत्तेः। श्रवणं क्यों वो भी जी। वेगः पक्षः परमेश्वरः तो परमेश्वर पक्ष निराकृतः परमेश्वरः परमकारुणिकः कथं जनान् घीषयेत् कियत् जनाः परमेश्वरेभ्यः कः कम्पते। द्वितीयः पक्षः परमेश्वरः यः उद्यतः उद्यतं वज्रं तेन भवति भीतिः तेन भीतिः भवति और तत्र भवति भिया कंपन। तृतीयः पक्षः भवति तृतीयः पक्षः परमेश्वर एव तत् तृतीये पक्षे प्राणस्य वायुआत्मकत्वात् गतिवत्वात् प्राणस्य तदेजनं प्राणेनैव भवति। मादभयं वज्रमुद्यतं इत्यस्यापि तत्रोपपत्ति वायुरेव व्यष्टिर्वायुरेव समष्टिः। अथ पुनरमृत्युं जयति अपपुनरमृत्युं जयति य एवं वेद। वायुरेव व्यष्टिः वायुरेव समष्टिः वायोः व्यष्टि समष्टि भेदाभावात् वायोः व्यापनशीलात् तत्र सर्वं प्रहति। वायुः सर्वत्र गो महान् इत्यपि तत्र वर्तते न्यायादिशास्त्रेषु। वायोः सर्वव्यापकत्वात् वायुरेव व्यष्टिः व्यष्टिशरीरावच्छिन्नः और वायुरेव समष्टि व्यष्टिशरीरावच्छिन्न लिंगात्मा समष्टिशरीरावच्छिन्न सूत्रात्मा लिंगात्मा उभयोः वायुव्यात्मकत्वात् य एवं जानाति अप पुनर्मृत्युञ्जयति य एवं वेद इति श्रुतेर्वायुविज्ञानात् अमृतत्वोपपत्ति। अर्थात प्राणात्मवादिनां प्राणे ये प्राणोपासकानां अमृतत्वं फलं भवति इति पक्षत्रयं यच्चत्वारः पक्षः एक परमेश्वर पक्षः द्वितीय उद्यत वज्र पक्षः तृतीयः प्राणपक्षः तृतीयः पक्षः। तो एवं प्राप्ते परमेश्वर एव कंपन हेतुरिति ब्रूमः। किं प्रतिज्ञातं परमेश्वरस्य एव कंपन हेतुत्वात्। परमेश्वरस्य सकल जगत कंपन हेतुत्वं शासकत्वात् भवति। परमेश्वरः तत्र शासनं भवति। शासनभयेन सर्वे वयं निषेद्धुं विमुखा विहितेषु प्रवर्तामहे। निषिद्धेषु विमुखा विहितेषु प्रवर्तामहे। तत्र शासनभयात् शासनं यतो हि परमेश्वरस्य शासनं वर्तते अत एव तत्र स्वातन्त्र्येण वायोः अपि कंपनहेतुत्वं नास्ति। वज्रस्य उद्यत वज्रस्य कंपनहेतुत्वं नास्ति किन्तु परमेश्वरस्य एव कंपनहेतुत्वम् उक्तं च अन्यत्र तैत्तिरीय शाखादौ
भीषास्मात् वायुः भवति तत्र भीषणम् अपि कंपनहेतुत्वमेव। यस्य शासनभयेन सर्वे वयं निषिद्धेषु विमुखाः। परमेश्वर एव परमेश्वर भिया सर्वो जनाः निषिद्धेभ्यः पराङ्मुखाः और विहितेषु आभिमुख्येन प्रवर्तन्ते। एवमेव यत् शासनभयादेव वायुआदीनां स्वस्वाधिकार प्रवृत्तिः। वायुआदीनां स्वयं तु न भवति। वायुवादीनां परमेश्वरेण लब्धसत्ताकः स्फूर्तिः एव वायुः स्वस्वव्यापारेषु प्रवर्तते। स्वस्वाधिकार प्रवृत्तिः भीषास्मात् पातः पवते इत्यादिषु अवगम्यते। कल्याणमूर्तिरपि परमेश्वरः शासकतया भयदर्शनो भवति। भयविनहोयिन प्रीति परमकारुणिकः अपि परमेश्वर यदा परमकारुणिका माता बालकं भीषयन् तर्जयन् तत्र विहितेषु नियोजयति। स्नानादिषु और किं भक्षणादौ पयःपानादौ भीषयन् तर्जयन् नियोजयति और अशुभेभ्यः अभिहितेभ्यः भीषयन् तर्जयन् बालकं ततः किं निवारयति। एवमेव परमेश्वरस्य भीषणम् अपि अनुग्रहात्मकत्वमेव कारुणिकत्वमेव। तो पूर्वपक्षेण यत् प्रोक्तं यद् भीषास्मात् भीषण परमेश्वरस्य परमकारुणिकत्वात् परमेश्वरः न कमपि भीषयितुम् अर्हति तन्न कारुणिकत्वे सति अपि परमेश्वरस्य भीषणत्वम् और कंपनहेतुत्वे नास्ति बाधा। तस्मात् राजमुखं भीष्मं भावुकम्। तो परमेश्वरः शासकः श्रूयते। तस्मात् राजमुखं भीष्मं भावुकं। तस्मात् स्वामितया सकल जगदभय हेतु ईश्वर एव इति कंपनाधिकरणम्। अस्य शिवार्कं मणिदीपिकां किञ्चित् उद्देश्यामः। समयः कति जातः? अच्छा 6:00 इदानीं तु समयः भवता पठितुं शक्यते। शिवमणिजी सन्ति न वा निर्गताः? उत्तराधिकरणम् अवतारयति प्रासंगिकम् इति मनुष्याधिकारोक्ति प्रसंगाद अवगतम्। मनुष्याधिकारोक्ति को आसीत् अंगुष्ठमात्र अर्भकौकत्वात्। तत्र अंगुष्ठमात्र हृदय दहरविद्यायां परमेश्वरस्य मनुष्याधिकारात् ये किमासीत् मुष्टिपरिमितम् अंगुष्ठमात्रत्वं यत्र निरूपितं तत्र देवातयो अपि उपासनाधिकारिणः इति यावत् साध्यम्। मनुष्येषु अपशूद्रात् त्रयो वर्णाः इत्यधिकारी निरूपणं कृत्वा तेन तत्र मनुष्याणामेव अधिकारः इति मनुष्यव्यतिरिक्त सर्वव्यावर्तकं नापि सर्वेषां मनुष्याणाम् अधिकारः। मनुष्याधिकारत्वात् तत्र मानवजातिसामान्यात् सर्वेषामेव अधिकारः सिद्ध्येत। तन्निवारणार्थम् अग्रिमम् अपशूद्राद्यधिकरणं प्रवृत्तम्। तदनन्तरं सर्वो जनाः अपशूद्राद्यधिकरणे एवं सति किं कस्य किं येष्यति रुद्रापि अधिकृता स्युः त्रैवर्णिकानाम् अधिकारः स्यात्। तो तत्र शासकः ईश्वरः वर्तते। ईश्वराज्ञायाः अतिवर्तनं भयहेतुः। तत्र ईश्वरस्य कंपनाधिकरणे ईश्वरस्य भीषकत्वम् अर्थात भीषयन् तर्जयन् ईश्वरः अभीतेभ्यः जनान् निवारयति और विहितेषु प्रवर्तयति इति अस्मिन् कंपनाधिकरणे प्रतिपादितम्। तथा च अधिकारिणां सर्वेषां अंगुष्ठपरिमितं हृदयम् अस्ति इति अंगुष्ठमात्रत्वश्रवणस्य न कश्चित् अनुपपत्तिरिति प्रदर्श्य प्रकृतम् अंगुष्ठवाक्यविचारम् एव अनुसृत्य
तो सैव अंगुष्टमात्रः पुरुषः ये तत्प्रकरण पठित वाक्यांतर विचारं करोति इत्यर्थः। अनेन वक्ष्यमाणाधिकरण अधिकरणस्य अंगुष्टाधिकरणेन संगत्या प्रवृत्तिः न तु प्रासंगिकेन अधिकारी विचारेण इति दर्शितं भवति। अस्मिन् सूत्रस्य सम्बन्धः प्राक्तनेभ्यः सूत्रेभ्यश्च सम्बन्धः ज्ञापयति अप्पय्यदीक्षितः। कंपनात् अत्र प्रकरणेन प्राणवज्रश्रुतिभ्यां च संशयम् अभिप्रेत्य प्रकरणकीर्तन पुरस्सरं प्राणवज्रश्रुतियुक्तं विषयव्याप्तम् उदाहरति अंगुष्ठेति। श्रुतिः किम्? अंगुष्टमात्रं यदिदं किंच जगत् सर्वं प्राण एजते निःसृतं महद्भयं वज्रमुच्यतं य एतद्विदुरमृतास्ते भवन्ति। अंगुष्ठ प्रमित पुरुष प्रकरणे कठवल्याम् एवं प्रोक्तम् एतद् वज्रमुच्यतं महद्भयं किं महद्भयम् एतद् वज्रमुच्यतं य एतद् विदुः अमृतास्ते भवन्ति। तो अन्यो वा परमेश्वरे एव येषां प्रेरकः परमेश्वरेण भीता त्रस्ता सर्वो जनाः स्वव्यापारे प्रवर्तते। यद्वा वज्रमुद्यतम् अशनिः वज्रमुद्यतं परमेश्वरस्य कश्चित् वज्र इत्यादिभ्यः भीतः त्रस्तः कश्चित् उद्यतं वज्रं दृष्ट्वा सर्वो जनः विक्षति एवं वज्रमिव उच्यतम्। अत्र वज्र उद्यतं वज्र इति वज्रमिव उद्यतं कश्चित् परमेश्वर व्यतिरिक्तम् अवलोक्य जनाः स्वस्वव्यापारे प्रवर्तन्ते इति वा स्थितिः। अथवा तत्र कश्चित् वायुरेव स्वयं स्वैरेणैव केनापि अप्रेरितेन एव जनान् भीषयति इति वा स्थितिः। तो वायोः अपि भीषकत्वं वर्तते। ये किं प्राणाः उत्क्रामन्ते ऊर्ध्वप्राणाः उत्क्रामते जर्षे यूनावृद्धमुपागते ऊर्ध्वप्राणाः उत्क्रामन्ति किम् उत्क्रामन्ति ये बहुधा रामचंद्र महाभाग यूनावृद्ध उपागते ऊर्ध्वप्राणाः उत्क्रामन्ते यूनावृद्ध उपागते। युवकानां प्राणाः कश्चित् वृद्धाः तदभ्युत्थानादिभिः यदि वृद्धाः न सत्क्रियन्ते तो प्राणाः उत्क्रामन्ते। प्राणेषु अपि प्राणावच्छिन्नं चैतन्यं तान् प्रेरयति। तत्र प्राणावच्छिन्न चैतन्यात्मकः परमेश्वरः तान् उत्थापयति। उत्थाय तेषां वृद्धानाम् अभ्यर्थनादीनां कृते तान् उत्थापयति। ऊर्ध्वप्राणः उत्क्रामते वृद्धा यूनावृद्ध उपागते। तो स्वातंत्र्येण भी प्राणानामेव तत्र प्रवृत्तिः स्यात् संभवति किन्तु अत्र निषिद्धम्। अत्र हि मन्त्रे प्राणनिर्दिष्टनिमित्तकं कम्पनमुच्यते तत्तु तज्जनितभयहेतुत्वम् एव। उत्तरार्धे तस्यैव प्राणशब्दनिर्दिष्टस्य एतदिति परामृष्टस्य भयहेतुत्वेन विशेषतत्वात् भयपदं बिभेत्यस्मादित्यपादानविषय एच प्रत्ययान्तं भीतिहेतुः। विभेति अस्मिन् एच प्रत्यय विभेत्यार्थे भीतिहेतुः हेतुपरं न तो भाव प्रत्ययान्तं भीतिपरम्। एच विभेति अस्मात् इति अस्मिन् अपादानम् अस्मात् विभेति ये अस्य रामसलाइजेशन भीतरार्थानां भयहेतु भीतरार्थानां एच प्रत्ययान्तं भीतिहेतुः हेतुपरं न तो भाव प्रत्ययान्तं भीतिपरम्। वज्रपद समानाधिकरण कारिण्यात् प्राणशब्द निर्दिष्ट धर्म परामर्शक तद्वद समानाधिकरण्याश्च इति भावः। अस्त्येवं ततः किमित इत्याह परमेश्वरस्य इति ननु तथा भूतस्यापि परमेश्वरस्य शासकतया भयहेतुत्वं भूपालादेरपि इव युक्तम्।
परमेश्वरस्य तथा भूतस्यापि परमेश्वरस्य शासकतया भयहेतुत्वं भूपालादेरिव युक्तं श्रूयते चानन्तरम् अनन्तरमत्र एव तस्य भयहेतुत्वं भयादस्याग्निस्तपति भयात् तपति सूच्यः भयादिन्द्रश्च वायुश्च मृत्युर्थावति पञ्चमा न हि तस्यापि मन्त्रस्य अशनिपरत्वं वक्तुं युक्तम्। ओ भट्ट जी, बॉबी भट्ट, विक्रम का बोलते थे पीडीएफ फाइल जी स्वामीचरण। इतः अग्रे भवता पठ्यते। श्रूयते च अनन्तरमन्त्र एव तस्य भयहेतुत्वम्। अत्र भयः अस्मिन् एच् प्रत्ययः अपादान विषय एच् प्रत्ययान्तं भीतिहेतुपरं न तु भावप्रत्ययान्तं न भीतिहेतु प्रत्ययपरं भीतिहेतुः भीतिहेतु परं तत्र भीतिहेतुः अत्र इति न तु भावप्रत्ययान्तं भीतिपरम्। पठामि स्वामीचरण। अस्त्वेवं ततः किं न इत्याह अयि भवतु भीतिहेतुकरत्वं एव स्यात् भीतिपरत्वं न स्यात् तेन किं स्युप्यति परमेश्वरस्य इति ननु तथा भूतस्यापि परमेश्वरस्य शासकतया हेतुत्वं भूपालादेव युक्तं य राजानः भीषयन्ति तो तद्वत् प्राणस्यापि भयहेतुत्वं परमेश्वरस्य शासकत्वात् तत्र भूपाल राजादिवद् परमेश्वरस्यापि भयहेतुत्वं भवत्येव राजानं सर्वो जनः विख्यति कदाचित् मिथ्यारोपे निग्रहीष्यति कारागृहे क्षेप्स्यति तो एवं राजानः सर्वेभ्यः भीयन्ते तो तत्र भयहेतुत्वं भूपालादेव युक्तम् और तथा भूतः परमकारुणिकः सन्नपि परमेश्वरः यतो हि परमेश्वरः शासकः अतएव तस्य अन्यशासकादिवत् सर्वेषां भीषकत्वं युक्तम् एव श्रूयते चानन्तरमन्त्र एव अग्रे पठ्य। श्रूयते चानन्तरमन्तर एव तस्य भयहेतुत्वं भयदस्याग्निस्तपति भयात् तपति सूर्यः भयाद् इन्द्रश्च वायुश्च मृत्युर्धावति पञ्चम इति न हि तस्यापि मन्त्रस्य शनिपरत्वं वक्तुं युक्तम्। अशनितो भयेनाग्न्यादीनां स्वस्वकार्येषु प्रवृत्ते अनुत्पत्तेः आनन्दमयप्रकरणे भीष्माद्वातः पवता इति परमेश्वराद् भयेनैव देवानां स्वस्वकार्येषु प्रवृत्ते उक्तत्वात् किं च विषयवाक्योपात्तं सर्वजगद्भयहेतुत्वम् असङ्कुचित सकलशासकस्य परमेश्वरस्यैव सम्भवति नत्वशनेः कतिपये क्षुद्रप्राणिभीतिहेतुः अपि च प्रकरणमिदं परमेश्वरस्येति निर्विवादम्। तत्र का प्रसक्ति? अटन्यादीनां दण्डोद्यतकरं वीक्ष्य दण्डादिभिः पशवः तिर्यक्षुतप्राणिनः भीत्या पलायन्ते सर्वेषां भीषकत्वम् अशनीति शस्त्रविशेषस्य एव न भवितुमर्हति अत एव तत्र परमेश्वरस्य एव भीषकत्वम् इति प्राप्यते। अपि च प्रकरणमिदं परमेश्वरस्य इति निर्विवादं तत्र का प्रसक्तिः अशनिवर्णनेन इत्याशङ्का तत्र अशनीति पदस्य प्रयोगः किमर्थं कृतं तत्र कथं प्रोक्तम् अशनिः इति आशङ्कां हेत्वन्तरेण निराकुर्यन् अशनिपूर्वपक्षम् उपसंहरति तस्मात् अग्रे पठ्यते तस्मादिति अयमाशयः। जी परमेश्वरस्य भयहेतुत्वं श्रुति प्रसिद्धमशने लोक प्रसिद्ध मृत्युभयत्रापि अवशिष्टम् अथापि अत्र समभिविवाहृत वज्रश्रुत्य अनुग्राहक अशनिगतमेव ग्राह्यम् न तु मंत्रांतर समर्पितं मंत्रांतरगतम् असंकुचितत्वं तु परमेश्वरस्यापि तस्यावशिष्टम् न हि परमेश्वरम् अजानानास्ततो भयात् कंपन्ते। ब्रह्म प्रकरणेऽपि अस्मिन् ऊर्ध्वमूलो यदशाखा
एषो अश्वत्थ सनातन इति संसार वृक्ष कीर्तन वद शनि अशनि वर्णनम उपपद्यते। तन्मूलत्वेन ब्रह्मप्रतिपत्त्यर्थं तत्कीर्तनम् इति चेत् ब्रह्मोपासनाङ्गत्वेन अशन्युपासना सिद्ध्यर्थम् अशनिवर्णनम् इत्यस्तु। दृश्यते ह्युपकोशलविद्यायां ब्रह्मोपासनाङ्गत्वेन अशन्योपासनाविधानं। तस्माद् यथेशान श्रुतेरङ्गुष्ठमात्रः परमेश्वरः तथा वज्रश्रुतेर अशनिरेव कंपन हेतु। यद्यपि वज्रशब्दः शक्रायुधेऽपि प्रसिद्धः उद्यतशब्दोऽपि तत्रैव स्वारसिकः। उद्यतायुधदोर्दण्डा इत्यायुधेष्वेव उद्यतत्वप्रसिद्धेः। इंद्रो वृत्राय वज्रमुदयच्छत इत्यादि श्रवणात् तथापि शक्रायुधस्य सुरादिभयहेतुत्वं श्रुतिपुराणादिभिः अवगन्तव्यम्। अशनेस्तल् तद विपरीतेन यदा यदि वज्र इत शक्रस्य वज्र उद्यत हस्तस्य शक्रस्य भयहेतुत्वं न भवति किन्तु भयनिवारकत्वं भवति। यत इंद्र भयामहे ततो नो अभयं कृति भगवन् मघवन् तत्र उच्यते एक अभयंकरी विद्या वर्तते। यत इंद्र भयामहे ततो नो अभयं कृति मघवन् शक्ति तव तन्न ऊतये विद्विषो विमृधो जये स्वस्तिदा वशस्पतिर्वित्रः विमृधो वशी वृषेन्द्रः पुरहेतुनः स्वस्तिदा अभयंकरः। अनेन अनया विद्यया भीतिः निवर्तते, भीतिः अवगच्छति। वज्रोद्यत हस्तेन इंद्रः जनान् भीषयति इति वक्तुं न शक्यते। असुरान् अर्थात् ये असुरादीनां निग्रहाय इंद्रः वज्रपाणिः वृत्रादीनाम् असुराणां निग्रहाय एव इंद्रो वज्रपाणिः। तत्र उदाहृतं ऋचा अर्धर्चा उदाहृता इंद्रो वृत्राय वज्रमुदयच्छत। अशनिरपि उदगच्छतः परमेश्वरेण उद्यतत्वम् अस्ति तथापि नोद्यत श्रुतिभङ्गः। ये उद्यत वज्रोद्यत इति श्रुतिभङ्गः श्रुतेः बाधायाति श्रुतिः व्यर्थं गच्छेत्। तत्तु वज्रोद्यत उपक्रमगतत्वेपि प्राणशब्दोपि अशनावेव योजनीयः। प्राण अशनः क्वचिदन्यत्र ये आखणः तत्र ये पश्यति एवं प्राणोपासकं विद्विषेत तो तस्य यथा आखणः आखणः नाम ढेला इति मृत्तिकाया ढेलाः पाषाणोपरि निक्षिप्तः यथा चूर्णं भवति एवं प्राणोपासकस्य अपकर्तारः नश्यन्ति एवं उपनिषत्सु लिखितम्। तो यदि प्राणोपासकस्य अपकर्तारः एवं नश्यन्ति तो तर्हि प्राणस्य वज्रात्मकत्वम् और वज्रस्य च अभेद्यात्मकत्वम् अपि भङ्ग्या स्वीक्ष्यते। कथम्? उपक्रमगत प्राणशुद्ध्यनुसारेण प्राणवायुरेव कंपन हेतुः इति उदीयः। अग्रे तन्निमित्तं हि शरीरात्मकस्य सर्वस्य जगतस्य चलनं महद्भयं वज्रम उद्यतम् इत्यत्र प्राण इत्यनुपञ्जनीयम्। आज प्राण निमित्तिकमेव इयम् अनुसञ्जनीयम्। जी अनुसञ्जनीयम्। तथा च प्राण निमित्तिकमेव महाभय हेतु अशनेर उद्गमनम् इत्यर्थः। यद्यपि बाह्यवायुरेव धूम ज्योतिष सलिल संवलितो विद्युस्तनयितनयो वृष्ट्यस्निभावेन विवर्तते। धूमज्योति महा भवता पठितं मेघदूतः। धूमज्योति सलिलपवनां सन्निपातः क्व मेघः।
संदेशात् धूम वाक्पटकरणे प्राणिप्रापणीय पित्योत्सुक्यादपरिगणयन् गुह्यकस्तं ययाचे कामार्ता हि प्रकृतिकफलाश्चेतना चेतनेषु चेतना चेतनेश यहाँ विवर्तवादः एव स्वीकृति अप्पय्य दीक्षितेन एवमाच विद्युत धूम ज्योति सलिल संवलितः विद्युत स्तनयितनो वृष्ट्यशनि भावेन विवर्तते न एभ्यः एवं विदोऽर्थः इदानीं वैज्ञानिकैः ज्ञायते कविभ्यः पूर्वमेव विद्युत स्तनयितनुः ये कनिक्रदद्देवः पर्जन्यो विबर्खतु इति रुद्र्यां मन्त्रः आयाते तो तत्सर्वं धूमज्योतिसलिलसंवलितः विद्युत् स्तनयितनो वृष्टि अशनिभावेन वर्तते एवमाचार्य सत्यं पूर्वमेव विज्ञानं प्रदर्शितमस्ति यदि अनुसन्धानमात्रं क्रियते न तु आन्तरप्राणवायुः अत्र धूमज्योतिसलिलसंवलितः विद्युत् स्तनी अतनिभावेन बाह्यवायुः प्रवर्धते यहाँ भी वैदिके ऋषिभिः तु बाह्याभ्यन्तरवायोः बाह्याभ्यन्तरविवाहः पूर्वं व्यष्टिश्च समष्टिश्च इति मन्त्रेण स बाह्य एव समष्टिरेव समष्टिः व्यष्टिः एक एव वायुः व्यष्टिशरीरे लिङ्गात्मना और समष्टिशरीरे सूत्रात्मना व्याप्नोति तो सा एव वायुः रुद्रात्मकत्वेन तत्र रुद्र्यामपि स्तुताः नमस्ते नमो कनिक्रदद्देवाः पर्जन्यो विवर्गतो अहानिशं भवन् पुनः शं रात्रि प्रतिदीयताम् इत्यादि अप्रतिरथ सूक्ते कनिक्रदत् अपि कनिक्रत् इत्यपि वायोः बाह्यवायोः इव किं नाम वायोरेव अशन्यादिभावेन वायोरेव विवर्तः वर्तते वायुरेव धूमज्योति इत्यादि और विद्युत स्तनयितनु इति भावेन विवर्तते तो बाह्यवायुः विवर्तते आन्तरः वायुः न विवर्तते इति न वक्तव्यं पूर्वपक्षद्वयेपि अमृतत्वफलश्रुतेरुपपत्तिमाह वायुरेव इति व्यष्टिः पृथक् पृथक् प्रमाणादिरूपेण विविधा व्याप्तिः अग्रे पठितम् अश्रूं व्याप्तौ इति धातोर्व्यष्टिशब्दो व्यक्तिः समष्टि समन्तात् सर्वसाधारण्येन सूत्रादिरूपेण व्याप्तिः पुनर्मृत्युम् अपजयति अपहन्ति पुनर्न म्रियते मुक्तो भवति इत्यर्थः यद्वा अपमृत्युं पुनर्मृत्युं च जयति इत्यर्थः यद उच्येत वायुविज्ञानाद् अमृतप्राप्तिर्न सम्भवति तदा शिवम् अविज्ञायेति श्रुतेः अपपुनर्मृत्युः यही वर्तते यदा चर्मवदाकाशं वेष्टयिष्यन्ति मानवाः तदा देवमविज्ञाय तदा शिवमविज्ञाय तदा देवमविज्ञाय खस्यान्नोद्विष्यते दुःखस्यान्तो वैष हाँ अपपुनर्मृत्युं जयति इत्यस्यातीते क्वचित् जन्मनि अपमृत्युं यथा प्राप्तः न तथोक्तरूपवायुविज्ञानानन्तरं पुनरपमृत्युं प्राप्नोति इत्यर्थः इति। एवं तर्हि ब्रह्मोपासनाफलस्य एतदशन्युपासने प्राणोपासने वा तदङ्गभूते श्रवणम् इत्यस्तु दृष्टं हि सोमापोषणं तयितामालभेत पशुकामा इति प्रधानसम्बन्धित्वेन अवगतस्य पशुफलस्य औदम्बरो यूपो भवत्युर्ग्वा उदम्बर ऊर्कपशव ऊर्जैवास्मा ऊर्जं पशुन् वरुन्धे इति तदङ्गविधावपि श्रवणम् अभ्युपगतं च प्राभाकरै अष्टवर्षं ब्राह्मणम् उपनयित तमध्या अपयीत इत्यत्र प्राधान्य अध्यापनफलस्य आचार्यकस्य तदङ्गोपनयन विधौ श्रवणम् अङ्गीकृतश्च सर्वैरपि मीमांसकैः
अत्र स्पष्टं न भवति स्वामीचरण। अंगीकृतश्च सर्वैरपि मीमांसकैः इष्ट्यश् इष्टि इष्टि इष्ट्यन्वयिनां वारणवैकं कदादि पात्राणाम् इष्ट्यपेक्षिताग्निसम्पादकत्वेन इष्ट्यङ्गकल्पस्य आधानस्य प्रकरणे श्रवणं इति समुच्चयार्थः उपपत्तेः क्या शब्दः चकार शब्दः अत्र कीदृशः वर्तते। ये अस्मिन् मूले यः चकार इति शब्दः वर्तते इति प्राप्ते ब्रूमः परमेश्वरस्य सकलजगत्कम्पन हेतुः तस्मात् अत्र चकारः भाष्ये यः चकारः वर्तते आचार्यस्य तदङ्गोपनयन विधौ श्रवणात् अंगीकृतः ये औदुम्बरो यूपः भवति ऊर्ध्वा औदुम्बरः ऊर्ध्वपशवः ऊर्जैवास्मो ऊर्जं प्रसु अवरुन्धे इति तरङ्गविधौ श्रवणम् अभ्युपगतं च प्राभाकरैः प्रभाकराणां मते अष्टवर्षं गर्भात् अष्टवर्षं ब्राह्मणमुपनयीत तमध्यापयीत इत्यत्र प्रधान अध्यापन फलस्य प्रधान उपनयनं तदनन्तरम् अध्यापनं तस्य फलस्य आचार्यस्य तदङ्गोपनयनविधौ श्रवणम् अंगीकृतश्च सर्वैरपि मीमांसकैः अत्र चकारः अस्मिन् मूले चकारः वर्तते। यदिदं किंच अत्र जकारः यदिदं किंच जगत् सर्वं यदिदं किंच यः चकारः भाष्ये क्वचित् वर्तते। यदिदं किंच जगत् सर्वं प्राण एजति निःसृतम् अत्र मन्ये अत्रत्यः किंच इत्यस्य अग्रे चकारः वर्तते। तो अस्य चकारस्य यदिदं किंच अत्र चकारः ये कस्मिंश्चित् वैकङ्कत इति अत्र चकारः मीमांसकैः इष्टन्वयिनां वारणवैकङ्कतादि पात्राणाम् ये वारणवैकङ्कतादि पात्राणाम् इष्टि अपेक्षिताग्निसम्पादकेन इष्ट्यङ्गकल्पस्य आधानस्य प्रकरणे श्रवणम् इति युक्त्यन्तर समुच्चयार्थ उपपत्तेश्च चकार इति पदस्य प्रयोगः। यथा एकस्मिंश्चित् कृत्यविशेषे इष्टन्वयिनां वारणवैकङ्कतादि पात्राणाम् इष्टि अपेक्षिताग्निसम्पादकेन इष्ट्यङ्गकल्पस्य अप्रधानस्य प्रकरणे श्रवणं भवति युक्त्यन्तरसमुच्चयार्थम् उपपत्तेः च शब्द उपपत्तेश्च अस्मिन् चकारः उपपत्तेश्च ये चकारः अस्मिन् अर्थे प्रयुक्तम् अभ्युपगतं च प्रमाणैः अष्टवर्षं ब्राह्मणोपनीतमध्यापयित इति प्रधानाध्यापनफलस्य आचार्यस्य तत्र उपनयन और अध्ययनयोः उपनयनम् अध्ययनं च अत्र ईदृशं चकारः अस्मिन् अर्थे चकारः वर्तते। उपपत्तेश्च इति च शब्दः चकारस्य कति अर्थाः भवन्ति। चकारार्थ उपचय अनुवाचय इतरितर्योगः समाहारः अन्वाचयः समुच्चयः स्वामी ब्रह्मपुत्रं माला मिलिता स्वामी पद मिलितादीशो वह तत्रैव आसीत्। जी हाँ पूजा अभ्यन्तरे आसीत्। प्राणः कंपनादिति धर्मनिर्देशेन सह एकस्य धर्मः प्राणस्य ऐजिरी प्राणस्य वायुयात्मकत्वाद् वायोः कंपन
स्वभावत्वात् प्राणः कम्पनादिति धर्मनिर्देशेन सा हेतु अधिकरणान्तरेषु इव सूत्रयितव्यः। परमेश्वर इति साध्यमात्रं हि परमेश्वरोपदेशात् चान्यः अतएव स ब्रह्म वदतीति चेत न प्राज्ञो हि प्रकरणात् इति सूत्रगतैर् अन्यशब्दादिभिः लब्धम् परिसमाप्तिः लब्धम् आध्यायपरिसमाप्तिः तदपेक्षेषु अधिकरणेऽपि अनुवर्तते। तथापि कम्पनात् कार्याद्यथ तद्हेतुत्वेन अवगम्यते। स परमेश्वर कम्पनाद्धेतोः इति आवृत्या योजनेन कम्पनाद् इत्येतदेव लाघवार्थं प्रतिज्ञाहेतु उभयपरं सूत्रनिर्मितम् इत्यभिप्रेत्य सिद्धान्तप्रतिज्ञां दर्शयति। परमेश्वर एव कम्पनहेतुः। अग्रे पठ्यते। यद्यपि शरीर कंपन हेतुत्वं प्राणवायो संभवति, भये जनन द्वारा कंपन हेतुत्वम् अशने संभवति। तथापि महद्भयम् इति विशेषणात् भयादस्याग्निस्तपति इत्युत्तरमन्त्रे अस्य इत्यनेन प्रकृतं कंपनं हेतुं परामृश्य तद्भयाद् अज्ञादिनां स्वस्वाधिकारे प्रवृत्तेरुक्तेश्च शासकत्वात् भये जनन द्वारा यत् कंपन हेतुत्वं तद इह विवक्षितम् इत्य अवसीयते। न कंपन हेतुत्व मात्रं नापि भये जनन द्वारा कंपन हेतुत्व मात्रम्। महद्भयं वज्रम् उद्यत इत्यस्य एतत् शब्द परामर्शनीयं। प्रकृतं कंपनं हेतुत्वं प्रत्युत्थितं वज्रम् इव महाभय हेतु इत्येवं रूप विशेषेण समर्पकतया तदेकवाक्यत्वे संभवति। प्राण इत्यस्यानुषङ्गं कृत्वा प्राणनिमित्तम् एव महाभय हेतु अशनिः विवर्तत इत्येवम् अर्थपरतया भिन्नवाक्यत्वकल्पना अनुपत्तेः। अनुषङ्गवाक्यभेददोषद्वये परिहारार्थं वज्रशब्दलक्षणाया युक्तत्वात् एवं महद्भय इत्यस्य कंपन हेतु विशेषणत्वे स्थिते तस्य कंपन हेतुतो अत्र स्पष्टं न भवति। कंपन हेतु विशेषणत्वे स्थिते तस्य कंपन हेतुत उपयुक्त द्वार समर्पकतया अन्वय संभवे। कंपन हेतु विशेषणत्वे स्थिते तस्य महद्भय इस्य कंपन हेतु भयस्य कंपन हेतुता उपयुक्त द्वार समर्पकतया अन्वयः संभवति। कंपन हेतुता उपयुक्त द्वार समर्पकत्वेन समर्पकतया तस्य वज्रस्य महद्भयम् इत्यादि कंपन हेतुत्व विशेषणं कंपन हेतुत उपयुक्त द्वार समर्पकतया अन्वय संभवे। तदना परत्व कल्पना उपपत्तिष्य तद अनाकांक्षित परत्व कल्पना पराकांक्षित कल्पना कंपन हेतु यदि महद्भयस्य वज्रस्य एव वज्रशब्दलक्षणायाः तत्र किं वज्रशब्दलक्षणायाः युक्तत्वात् वज्रवत् परमेश्वरः वार्त्रघ्नोऽसि वज्र इति तत्र शक्यते केनापि पयाजि लक्षणया व्यञ्जनया वा वज्र इत्यस्य वज्रधर इत्यपि अर्थः भवितुं शक्नोति। तो अत्र कंपन सर्वं जगत् भयजनन द्वार भूत शासकत्व समर्पकतया सर्वं जगदित्यस्य असंकोचनीयस्य परमेश्वरस्य शासनाभिज्ञानात् अज्ञादिविषयत्वेन तदाकांक्षितार्थ समर्पकत्व संभवे। तद अनाकांक्षितार्थ परत्वकल्पना उपपत्तिश्च। तत्र आकांक्षितार्थ समर्पकत्वं यद्यपि संभवति
तथा आकांक्षितार्थ आकांक्षितार्थ समर्पकत्वे सति अनाकांक्षितार्थ परत्वकल्पनायाः अत्र प्रसङ्गः स्यात्। तदनाका कम्पनहेतुत्व उपेतुद्वार समर्पकतया अन्वय संभवः यद्यपि अन्वय कंपन हेतुता उपयुक्त द्वारा समर्पकतया अन्वयः यद्यपि संभवति तो अस्मिन् अनाकांक्षित परत्व कल्पना उपपत्तिश्च अस्मिन् अनाकांक्षित परत्व कल्पनायाः तत्र किं भवति संभवः भवति किन्तु उत्तरमन्त्रस्य तत्र यद्यपि अनाकांक्षित आकांक्षित कल्पनायाः आकांक्षित अर्थ समर्पकत्वं संभवति तेद अनाकांक्षित अर्थ परत्व कल्पना अनुपपत्तिश्च। यत्र आकांक्षित अर्थस्य समर्पकत्वं भवति तत्र अनाकांक्षितार्थस्य समर्पकत्वम् अनुपपन्नम्। स्पष्टं न भवति। सौत्रहेतोर्वाक्यविशेषणं दर्शयिताग्रे शासकत्वात् भयति पाशकत्वात् भयति। भय जनन द्वारेति शेषः अत एव परमकारुणिकस्य परमेश्वरस्य शासकत्वेन भयजनकत्वम् उपादयति। यस्य शासनं भयेन इत्यादिना भीष्मं भयंकरं भावुकं भवनशीलं वृषपतपदे इत्यादि सूत्रेण ताच्छील्यार्थे भूधातोः रुकन प्रत्ययः भयंकरं भवितुंशील वद इत्यर्थः। यद्वा भावुकं मंगलं शासकतया भयंकरम् अभिपरिणामे श्रेयस्करम् इत्यर्थः। स्वश्रेयसं शिवं भद्रं कल्याणं मंगलं शुभं भावुकं भविकं भव्यं कुशलं क्षेमस्त्रियां स्वस्थं चात त्रिषु दव्ये पापपुण्य सुखादि च इति अमरसिंहोक्ते। अत्र प्राकरणिकानां ब्रह्मलिंगानां पूर्वपक्षे कंपन हेतो अन्यत्रैवाशया तत्र तदन्वयो स्पष्ट इति स्पष्टास्पष्ट ब्रह्मलिंगता इति कंपनाधिकरणम्। यौगिकार्थपरत्वात् परत्वात् वज्र विष्णुरेव इति सिद्धान्तः। वज्रायुधः वज्र धूतैरनद्यतनत्वलिंगाय वज्रमिन्द्रायुधम् इति पूर्वः पक्षः सप्राण जगच्चेष्टयति रूपादिनी निरवदाशात् विष्णुलिंगात् मुक्तिप्रदत्वलिंगात् वर्जनात् वज्रम् इति वर्जनात् वज्रम् इति ये व्युत्पत्तिः किं समीचीनं भवति। वर्जनात् विवरणं व्युत्पत्तिस्तु विवरणं भवितुमर्हति। वज्रं वर्जनात् वज्रम् इति लिखितं। हाँ, विवरणम् इति वक्तुं भवितुमर्हति। वर्जनात् वज्रम् और तत्र वर्जनात् मुक्ति प्रदानादि विष्णुद्वारात् तत्र यौगिकार्थपरत्वात् वज्रः विष्णुरेव इति सिद्धान्तः। ये आनन्दतीर्थमते एवम् ऊहितम्।
चिद गगन चंद्रिका विचार्यते। अथ त्रिविधतापापहाराय न कोऽपि दृष्टोपायः प्रभुतां थत्ता इति शक्तिराश्रयणीया आश्रयणीया एव इति स्तौति। तत्र पूर्णिमाप्यहः मे न तापः ये तद्दिनम् अधीतम् अस्माभिः। एकवारं पुनः पठ्यताम्। त्वत्पदस्मृतिविधूतकल्मषं तत्पदस्मृतिविधूतकल्मष सर्वतः स्फुरितपूर्णभाघनम् सर्वतः स्फुरितपूर्णभाघनम् सिद्धचक्रमिह मोदते शिवे सिद्धचक्रमिह मोदते शिवे पूर्णिमाप्यहः मे न तापः। पूर्णिमाप्यहः मे न तापः। हे शिवे, पूर्णिमापि तादृशं मे त्रिविधं तापं नापहरति यथा त्वत्पदस्मृत्याः कल्मषं। तत्र कल्मषं अत्र कल्मषं भवति मलत्रयम् अपाकृत्य मम स्वसंविदाकारतया स्वप्रकाशात्मसंविदः स्फुरितपूर्णभागनं तस्य स्फारः पूर्णतायाः स्फारः सर्वता भाघनं घनीभूतं सान्द्रघनीभूतम् आनन्दं यथा स्फुरति तस्य नाम सिद्धचक्रम्। तादृशं सिद्धचक्रं ये सिद्धचक्रम् एव मन्मते ये प्रत्यभिज्ञाहृदयस्य अन्तिमे यद्वर्तते महामन्त्रानुसन्धाने किं वर्तते तदा प्रकाशात्म घनसार स्वसंविद देवता चक्रेश्वरत्व प्राप्तिर्भवति। स्वसंविद देवता चक्रेश्वरम् एव स्वप्रकाश तदा प्रकाश आनंद सार महामंत्र वीर्यात्मक पूर्ण अहंतावेशाद सदा सर्ग संहार कार्मिज देवता चक्रेश्वरता प्राप्तिर्भवति। तेषु चक्रेश्वरता प्राप्तिर्भवति। तो ये यस्य चक्रेश्वरत्व प्राप्तिः यद भवति स एव चक्रेश्वरः अत्र सिद्धचक्र इति पदेन निर्दिष्टम्। सिद्धचक्रमिह मोदते शिवे पूर्णिमाप्यहः मे न तापः। तदा स्वसंवित् किं सर्वसर्गसंहारकारी तत् सिद्धचक्रं यथा स्वसर्ग संहारकारी महामन्त्रान् वीर्यानुभवः यदानीं भवति तदानीं सर्ग सृष्टि स्थिति संहारकारी अर्थात् यः संवित्चक्रम् उदेति स संवित्चक्रम् एव सिद्धचक्रम्। तादृशं सिद्धचक्रं तत्र मोदते यस्मिन् तस्पूर्णाहन्तायाः स्पारदशायां तो तदानीं दुःखानाम् आत्यन्तिकी निवृत्तिर्भवति। और पूर्णिमाप्यहः मे न तापः मे अर्थात त्रिविध साचेदपार्था यदि ये किं भवति दुःखत्रयाभिघाता जिघासा साचेदपार्था सा जिघासा पुनः त्रिविधतापानाम् उत्पत्तिर्न भवति इति न केनापि तत्र शक्यते प्रतिज्ञातुं। एकवारं निवृत्ते सति पुनः त्रिविधतापानां पुनः उत्पत्तिर्भवति। किन्तु यदानीं संवित्चक्रम् उदयति संवित्चक्रस्य यदानीम् उदयः भवति सिद्धचक्रस्य तदनन्तरं त्रिविधतापानां कदानीमपि उदयः निवृत्तिर्भवति पुनश्च एतेषां कदानीमपि उदयः न भवति। शोभनम्। जी जी। कालत्रयस्य विलापकं शरीरं काल्याः साधकैरुपास्यते तदेव उचितम् अपि इति मनसि कृत्य परिपोषणाय भगवतः कृष्णस्याविर्भाव इत्याशयं चाविदधानो मातरं स्तौति। अत्र भूतभाविभवदर्थगर्भितं कालखस्मरमुपास्यते वपुः कालघस्मरमुपास्यते वपुः कालकर्षिणि वहन्ति योगिनः कालकर्षणि वहन्ति योगिनः कृष्णतः प्रभृति विश्वरूपताम् कृष्णतः प्रभृति विश्वरूपताम्
कालकर्षिणीम् उद्दिश्य महाकविः स्तौति। हे कालकर्षिणी, योगिनः कृष्णतः प्रवृत्ति विश्वरूपतां वहन्ति। ये कालकर्षिणी कीदृशी भवति? कालकर्षिणी भूत भावि भवदर्ह गर्भितम्। भविष्यत् भवत् इत्यस्मिन् भूतम् अपि गृहीतं, भावी अपि गृहीतं, भवदर्थम् अपि गृहीतं, किन्तु त्रैकालिकं यस्मिन् त्रिकालं यस्मिन् गृहीतं, भूतं भवत् भविष्यति गृहीतम्। वेदेषु वर्तते जेनेदं भूतं भुवनं भविष्यत् परिगृहीतम् अमृतेन सर्वम्। क्वचित् परिगृहीत इति स्थाने परिगृहीतम् इत्यपि शक्यते पाठान्तर शाखान्तर न्यायेन। भूतभावि भवदर्थगर्भितम्, भूतं भवद् भविष्यति परिगृहीतम् अमृतेन सर्वम्। येन अमृतेन कालघस्मरैव अमृतः भवति। कालं घस्मरति। कालस्य यत् वस्तूनां परिणामहेतुत्वं, पदार्थानां परिणामहेतुत्वं यत् कालस्य प्रसिद्धं, तं कालम् अपि यः आत्मसात् कुरुते, तादृशं तादृशं वपुः वपुः उपास्यते। कालकर्षिण्याः कालकर्षिणी नाम कालम् आत्मसात् करो। एकस्तु भूतः, भूतं वर्तमाने, वर्तमानं भविष्ये कर्षयति, निक्षिपति। भूतं वर्तमाने, भूतं वर्तमानं भूतं भवति, भूतं भविष्यत् भवति, वर्तमानं भविष्यत् भवति। एवं भूत भविष्य वर्तमान इति त्रिषु भूतं भवद् भविष्यति। यच्चान्यत्र कालातीतं तदप्योंकार एव। भूतं भवद् भविष्यति सर्वम् ओंकार एव, यच्चान्यत्र कालातीतं तदप्योंकार। त्रिकालावच्छिन्नं त्रिकाल अनवच्छिन्ने यः स्थापयति सा भवति कालकर्षि। तो सा कालकर्षिणी योगिनः कृष्णतः प्रभृति, कृष्ण प्रभृति योगिना, भगवान श्री कृष्ण विश्वाकारतां कथम विश्वात्मकत्वं योग बल पश्य मे योगम ऐश्वरम दिव्यम ददामिति चक्षु पश्य मे योगम ऐश्वरम। तो तत् योगम ऐश्वरम, ऐश्वरम योगम अर्थात विराट विश्वयोः विश्व विराटयोर ऐक्य विधायिनी या कालकर्षिणी शक्ति वर्तते योगिनां। तया उपकृताः, तया अनुगृहीताः योगिनः कृष्णप्रहृदयः योगिनः विश्वरूपतां वहन्ति। ते विश्वाकारा जायन्ते। अर्थात तेषां पिण्डाण्ड ब्रह्माण्डयोः ऐक्यं तैः अनुभूयते। यतो हि पिण्डाण्ड ब्रह्माण्डयोः अन्यत् बहिर्भूतं किमपि नास्ति। अतः अर्जुनेन यावत् तद् बहिर्भूतं तावत् अर्जुनः किमपि द्रष्टुं न शकितम् अर्जुनेन। एकादशम स्कन्धे अर्जुनः किमपि द्रष्टुं न शक्नोत्। इदानीं भगवता मितिमानमेयात्मकं दिव्यचक्षुंसि दत्तानि, तदानीं स तु अर्जुनः भगवतः विराट रूपं द्रष्टुं अशक्नोत्, द्रष्टुं शक्नुवान्। तो कालघस्मरः कालस्य कालं कवलीकर्तुं यत् भगवत्याः कालकर्षिण्याः यत् शरीरम् उपास्यते तच्च शरीरं कीदृशं? योगिन कृष्ण प्रभृति योगिनः तया कालकर्षिण्या उपकृताः विश्वरूपताम् अर्थात विश्वात्मकत्वम्। तत्र लिखितं योगसूत्रे विश्वं शरीरं अस्य योगिना एवं अभ्युपासीनस्य योगिनः विश्वं शरीरं भवति। यथा सर्वो जनः देहतादात्म्यापन्नः अहं प्रतीतिरप्येषा शरीराद्यवसायिनी, शरीरावसायिनी अहं कृशः गौरः खरवः प्रांशुः यद्वा गौरः कृष्णः इत्यादि देहपरिमितं यत्किमपि तस्य भवति देहपरिमितं प्रतीतिर्भवति, देहपरिमिता प्रतीतिर्भवति। तद्विपरीतेन शक्तिनिष्ठत्वात्मकं षडत्वात्मकं पंचकलात्मकं या संपूर्णं 14 यद्वा 200
विंशत्यधिकद्विशतभुवनात्मकोऽहम् एवं संपूर्णे दृश्य जाते तस्य शरीरबुद्धिः जायते। अस्य अर्थः कालकर्षिणी विश्वरूपतां वहति, सा कलकर्षिणी कालकर्षिणी विश्वरूपतां प्राप्नोति, विश्व प्रापयति न तु प्राप्नोति, स्वयं तु प्राप्ताः किन्तु साधकं योगिनम् अपि कृष्णरूपतां प्रापयति। कृष्णतः प्रवृत्ति कृष्णम् आरभ्य ये केचन योगिनः अभूवन् यद्वा कृष्णमुखाः सर्वेऽपि योगिनः। कृष्णः योगेश्वरः भवति यत्र योगेश्वरः कृष्णः, यत्र योगेश्वरः कृष्णः, यत्र पार्थः धनुर्धरः तत्र कृष्णः योगेश्वरः योगिनाम् ईश्वरः। अन्यत्र महारथमञ्जर्यामपि उक्तम्। षोडशसहस्र शक्ति को शक्तिः माधवः। महाभारतस्य अन्ते अर्जुनाय एक षोडशसहस्र शक्ति युक्तः माधवः एवं महार्थम् उपदिष्टवान्। अतः अस्य महार्थ संप्रदायः अतीव प्राचीनम् इति तत्र प्रतिपादितम्। तो कृष्णतः प्रवृत्ति अग्रेपि भगवतः योगेश्वरस्य कृष्णस्य अग्रे येषां पारंपरिका ये योगिनः भवन्ति तेषां विश्वात्मकत्वम् अर्थात् तेषां सर्वेण तेषां सृष्टि एक जो विश्वात्मकत्वं कालकर्षिण्या भगवत्या एव प्रसादितया साध्यते। अस्यैवं विधानवया समीचीनं वर्तते। भव्योच्यु इदानीं सर्वमपि विषयी भावापन्नम् अकारो वै सर्वावागिति श्रुत्या अकारेण उदपन्नं जगत् स्वात्मसात् कुरुति काली स्वयं सर्वोत्कर्षेण वर्तत इति तथ्यं विनेयेषु समासजन् मातरं स्तौति। इदानीम् अकारस्य अकारवर्णावच्छिन्ना यथा अकारः अकारेण सर्वावाक् संतृण्णा यथा शङ्कुना पर्णानि संतृण्णान्येवम् अकारेण सर्वावाक् संतृण्णा। एवं उपनिषद वाक्ये अकारेण संपूर्णं संतृण्ण व्याप्तं भवति। तो अत्र अनया श्रुत्या अकारेण उत्पन्नं जगत् स्वात्मसात् कुर्वति। अकारः एव अनुत्तरः, अकारः सर्ववर्णाग्र्यः अनुत्तरः स्वप्रकाशात्म शिवस्य वाचकः। तस्मात् उत्पन्नं जगत् स्वात्मसात् कुर्वति काली स्वयं सर्वोत्कर्षेण वर्तते। यत्किमपि अकारेण उत्पन्नं तत्सर्वं काली कलयति, सर्वं कलयति इति काली स्वयं सर्वोत्कर्षेण वर्तते। अर्थात ये विश्वोत्तीर्णत्वं विश्वं स्वस्मिन् प्रविलाप्य विश्वोत्तीर्णत्वं भवति इति तथ्यं विनेयेषु समासजन् मातरं स्तौति। शब्द स्पर्श रूप रसगन्धरूपजम् स्पर्शरूपरसगन्धरूप शब्द चिद विलस प्रभा विभिन्दति शब्दचिद्बलसभा विभिन्दति वृत्तिचक्रमकृताः षडध्वनो वृत्तिचक्रमकृता षडध्वनौ देशकालमयमूर्तिचक्रगा। देशकालमयमूर्तिचक्रगा। भगवत्याः एवं विधं रूपं शब्दस्पर्श रूप रसगन्धेभ्यः शब्दचिद विलस शब्द चैतन्यात्मक शब्देन यस्याः सप्तचिद विलसभा शब्दादि शब्दानां या यद आवरणं तत् प्रवेकं भवति विमर्शरश्मीनां तत्र मरीचीनां या आभा भवति प्रवेकः यस्मिन् स्वात्मतत्त्वं विचलितं वर्तते तां विभिन्दति या वृत्तिः क्रमकृताः क्रमेण अर्थात ये क्रमः तत्र पुरा आसीत् क्रमस्य क्रमकृता या वृत्तिः अत्र क्रमकृता क्रमः अत्र भवति। एकस्तु जागृत स्वप्न सुषुप्ति भूत जागृत स्वप्न सुषुप्ति सृष्टि स्थिति संहार तिरोधान अनुग्रह इति क्रमकृता या वृत्तिः और अन्य पक्षे या वृत्तिः उद्योगावभासन चर्वणलङ्ग्रासादिभिः या वृत्तिः जन्यते सा वृत्तिः षडध्वनः देशकालमयमूर्ति चक्रगा। सा वृत्तिः वृत्ति च क्रमकृता सा वृत्तिः चकारेण वृत्तिः विभिन्न शब्द चिद
बल चिद्वलसभा चिद्वलस्य चिद्वला अत्र बलत् कचि प्रत्ययः वर्तते चिद्वल किं बलच प्रत्ययः तु नास्ति अत्र चिद्बल अर्थेन अर्थचिद्बला नित्यत्वेन विद्यमाना इति अर्थः कृतः नित्येन शब्दचिद्बला या शब्दस्पर्शरूपरसगन्धा या वृत्तिः शब्दचिद्बला अत्र शब्द इति स्पर्श रूप रस गंध रूप और शब्द एभ्यः या चिद्बलसभा चैतन्येन अधिष्ठिता या वृत्तिः एभ्यः शब्दस्पर्श रूप रस गंध परिमिता या वृत्तिः एषु परिच्छिन्ना वृत्तिः यया परिच्छिन्ना येषां संकुचिता संकुचितं संकुचिता संवित् यया वृत्त्या वृत्तिं भिन्दति एतान् भिन्दति भेदनं कृत्वा और क्रमकृता क्रमशः या वृत्तिः षडत्व और देश कालमय मूर्ति चक्रम व्यापनोति सा मूर्तिः भवत्याः एव सा वृत्ति भवत्या एव रूपम् इति स्तुतम् अत्र अस्य व्याख्या श्वः विचारयिष्यामः। ओम नमोऽहं पदार्थाय लोकानां बुद्धिहेतवे सच्चिदानंद रूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घन स्वात्म परमात्मा वास्मि।